श्रीगोपिका गीतम् जयति तेऽधिकम् जन्मना व्रज श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यता दिक्षु तावका त्वयि धृतासव त्वाम् विचिन्वते शरदुदाशये साधुजातसत् सरसिजोदर श्रीमुषादृशा सुरतनाथ ते अशुल्कदासिका वरद निघ्नतो नेह किम् वद विषजलाप्ययात् व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् वृषभते वयम् रक्षितामुः न खलु गोपिका भवान् अखिलदेहिनाम् अन्तरात्मदृक् विघ्नसार्थितो विश्वगुप्तये सखमुदेयिवान् सात्वताम् कुले विरचिताभयम् वृष्णिधुर्यते चरणमीयुषाम् संसृतेर्भयात् करसरोरुहम् कान्तकामदम् शिरसि देहिनः श्रीकरग्रहम् व्रजजनार्तिहम् वीरयोषिताम् निजजनस्मय ध्वंसनस्मित भज सखे भवत् किङ्करीस्मनो जलरुहाननम् चारुदर्शय प्रणतदेहिनाम् पापकर्शनम् तृणचरानुगम् श्रीनिकेतनम् ते पदाम्बुजम् कृणुकुचेषु नः कृन्धिकृच्छयम् मधुरया गिरा मल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यति अधरसीधुना आप्याययस्वनः तव कथामृतम् तप्तजीवनम् कविभिरीडितम् कल्मषापहम् श्रवणमङ्गलम् श्रीमदाततम् भुवि गृह्णन्ति ते भूरिदा जना प्रकसितम् प्रिय प्रेमवीक्षणम् विहरणम् च ते ध्यानमङ्गलम् रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्ति यद्व्रजात् चारयन् पशून् नलिनसुन्दरम् नाथ ते पदम् शिलतृणाङ्कुरैः सीदतीति नः कलिलताम् मनः कान्तगच्छति यत्ते सुजातचरणाम्बुरुगम् स्तनेषु भीताः शनैः प्रियदधीमहि कर्कशेषु तेनाटवीमटसि तद्व्यथतेन किंस्वित् कूर्पादिभिर्भ्रमतिभिर्भवदायुषाम् नः।